महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गणनाथः सरस्वती रविशुक्रो बृहस्पतिः पंचकन्ना स्मरेन् नित्यं वेदवाणी प्रवर्तते। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। वेदशिवः शिवो वेदो वेदाध्यायी सदाशिवः तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। ओष्ठापिधानानकुलीदन्तैः परिवृता पविः सर्वस्यैवाच ईशाना चारुमामिह वादयेत्। इदानीम् आचार्यपरम्परावन्दनं। नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं त्रोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। भस्मोद्धूलितसर्वाङ्गं काञ्चनाभं यतीश्वरं दण्डं च ज्ञानमुद्रां च बाहुभ्यां दधतं क्रमात् षण्मतस्थापकं लोके कलौ शङ्करदेशिकं ध्यायेऽहं भगवत्पादम् अद्वैतज्ञानदायकम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। इदानीं वेदभाष्य संबंधी सायणाचार्यैः कृतं मङ्गलाचरणं। वागीशाद्याः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्याः स्युः तन्नमामि गजाननं। यत्कारुण्यकणस्पर्शान् मूको वाचस्पतीयति ब्रह्मोपेन्द्रशिवैर्वन्द्यां नौमि तां वागधीश्वरीं। यस्य निःश्वसितं वेदायो वेदेभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरम्। ऐतरेयब्राह्मणेऽस्ति काण्डमारण्यकाभिधम् अरण्य एव पठ्यं स्यादारण्यकमितीर्यताम्। आरण्यकानि पञ्चेति प्रोक्तान्यर्थविभेदतः महाव्रतमहः प्रोक्तं प्रथमारण्यके स्फुटं। गवामयनमित्युक्ते सत्रे संवत्सरात्मके उपान्त्यमस्ति यदहस्तन्महाव्रतनामकम्। सत्रप्रकरणे अनुक्तिररण्याध्ययनादिति महाव्रतस्य तस्यात्र औत्रं कर्म विविच्यते। एवं भाष्यकारस्य सायणाचार्यस्य मङ्गलश्लोकान् पठित्वा इदानीं वयं ऋग्वेदशान्तिपाठः यः अत्र आरण्यक उपनिषत् अध्ययने सम्प्रदायगतः शान्तिपाठः तं शान्तिपाठम् आदौ पठित्वा अग्रे आरम्भं कुर्मः। ओम श्री गुरुभ्यो नमः। हरिः ओम। भूमिमुपस्पृशेत् अग्न इळानम इळानम ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो नमो वो अस्तु देवेभ्यः। शिवानश्चन्दमा भव सुमृळीका सरस्वती माते व्योम सन्दृशी भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः।
स्थिरैरङ्गैस्तुष्टुवांसस्तनोभिर्व्यासेम देवहीतं यदायुः शन्न इन्द्राग्नि भवतामवोभिश्शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविता यशंयोश्यन्न इन्द्रा भूषणा वाजसातौ स्तुषे जनमसौ रतन्नव्यासीभिर्गीर्भिर्मित्रावरुणा सुम्नयन्ता त आगामन्तु त इह श्रुवन्तु सुक्षत्रासो वरुणो मित्रो अग्निः कया आनश्चित्र आभूवदूती सदा वृधः सखा कया शचिष्ठया वृता कस्त्वा सत्यो मदानां हिष्ठो मत्सदन्धसः दृढाची दारुजेवसु अभीषुणः सखी नामविता चरितॄणां शतं भावास्यूतिभिः यो पृथिविप्लानक्षराणि देशानि यच्छा नः शर्मा सप्रथाः उदितः शुक्रियं दधे तमहमात्मनि दधे अनुमामयि त्विन्द्रियं मयि श्रीर्मयि यशः सर्वस्य प्राणस्य बलः उत्तिष्ठाम्यनुमा श्रीः उत्तिष्ठत्वनुमायन्तु देवताः अदब्धं चक्षुरिषितं मनः सूर्यो ज्योतिषां श्रेष्ठो दीक्षेमाहिंसीः तच्चक्षुर्देवहीतं शुक्रमुच्चरत पश्येम शरदशतं जीवेम शरदशतं त्वमग्ने वृतपासि देव आमर्त्येष्वा त्वयि यज्ञेष्वीड्याः शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविरावीर्म एधि वेदस्य महाणीस्थश्रुतं मे मा प्रहासीर्नेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ऋग्वेदान्तर्गत आरण्यकोपनिषत् पठनस्य आरम्भे शान्तिमुक्त्वा इदानीं वयम् आरम्भं कुर्मः। नमः सर्वेभ्यः। संस्कृतभारती अमेरिका समायोजिते अस्मिन् वेदमहोत्सवे कार्यक्रमे अद्य जून् मासस्य 15 दिनाङ्कः गुरुवासरः। अद्य प्रातः दीपप्रज्वलनं गणपतिपूजनं संकल्पः एवं क्रमेण षडङ्ग संपूर्ण ऋग्वेदपारायणस्य आरम्भः सम्पन्नः। सायङ्कालसमये वेदार्थचिन्तनं भवेत् इति आशयः। संस्कृतभारत्याः लक्ष्यम् अस्ति सम्भाषणतः शास्त्रपर्यन्तं। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् इति आरभ्य शास्त्राध्ययनपर्यन्तं संस्कृतभारत्याः कार्यं विस्तृतम् उन्नतं श्रेष्ठं महत्वपूर्णम् अत्यन्तम् आवश्यकं विश्वे सर्वत्र चलति। अतः अत्र वेदार्थविचारः अपि संस्कृतभाषायाम् एव भवति चेत् उत्तमम् इति कृत्वा वेदार्थविचाराय यानि शास्त्राणि ये ग्रन्थाः यानि भाष्याणि प्रवृत्तानि तत्सर्वमपि
यतो हि संस्कृते एव अस्ति संस्कृतमंतरा वेदार्थचिन्तनं सर्वथा अशक्यम् अतः संस्कृतभाषा माध्यमेन एव वयं वेदार्थचिन्तने इदानीं प्रवृत्ताः। वेदः इत्युक्तौ ज्ञानं सत्ता लाभः एवं चत्वारः अर्थाः विविधेभ्यः धातुभ्यः ये जायन्ते तेभ्यः उत्पन्नः वेदशब्दः। विद् विचारणे, विद् सत्तायां, विद् लाभे, विद् चतुर्थः अर्थः कः? ज्ञाने। ज्ञाने नाम यस्य पदार्थस्य सत्ता अस्ति, यस्य पदार्थस्य सत्ता अस्ति इत्यस्य तात्पर्यं किम्? यः पदार्थः नित्यं सर्वत्र समानः परिपूर्णः तस्य एव सत्ता। एषः अंशः सामान्यतया भगवद्गीतायाः द्वितीये अध्याये यथा भगवान् श्रीकृष्णः अर्जुनम् उपदिशति नासतो विद्यते भावः नाभावो विद्यते सतः तस्माद् वचनात् वयं ज्ञातुं शक्नुमः। तेन सिद्ध्यति नित्यः सर्वगतः स्थाणुः अचलोऽयं सनातनः। एवं यः ब्रह्म इति वेदान्तिनः वदन्ति, ईश्वरः इति पौराणिकाः वदन्ति, एवं विभिन्नाः विभिन्नरूपेण वदन्ति। ऋग्वेदस्य प्रथमे मण्डले दीर्घतमसः सूक्ते अस्य वामीये तं पदार्थं, तं ब्रह्मपदार्थं, तं परमात्मपदार्थं एकं सत् विप्रा बहुधा वदन्ति एवं प्रकारेण ऋषयः बोधितवन्तः। एकं सत्, एकः पदार्थः अस्ति। भारतीय तत्वज्ञानस्य अभारतीय तत्वज्ञानस्य मध्ये मुख्यम् अन्तरम् इदमेव। एकः पदार्थः अस्ति इति भारतीयं तत्वज्ञानं, एवं सर्वव्यापकः सर्वशक्तिमान् सर्वज्ञः कश्चन एकः सर्वदेश सर्वकाल अविच्छिन्नः कश्चन पदार्थः नास्ति एव इति अन्यानि दर्शनानि, अन्यानि मतानि। अस्तु, सः एकः पदार्थः यस्य सत्ता अस्ति तस्य विचारः कर्तव्यः। विचारे कृते सति किं भवति? ज्ञानं भवति। ज्ञानोत्तरं किं भवति? लाभः भवति। एकः पदार्थः सच्चिदानन्दः सर्वव्यापकः सर्वज्ञः सर्वशक्तिमान् ब्रह्म इति पदार्थः अस्ति, तस्य विचारः आवश्यकः। विचारे कृते सति तस्य पदार्थस्य ज्ञानं भवति। ज्ञानानन्तरं तस्य पदार्थस्य लाभः भवति। तस्य पदार्थस्य ब्रह्मणः लाभः इत्यस्य अर्थः कः?
ಬ್ರಹ್ಮಣಾ ಸಹ ಏಕತ್ವ ಸಂಪಾದನಂ ಬ್ರಹ್ಮವಿದ್ ಬ್ರಹ್ಮೈವ ಭವತಿ ಬ್ರಹ್ಮಸನ್ ಬ್ರಹ್ಮಾಪ್ಯೇತಿ ಏವಂ ಮನುಷ್ಯಸ್ಯ ಜೀವನೆ ಏಕಪದಾರ್ಥಸ್ಯ ಸ್ವೀಕಾರ ಪ್ರಭೃತಿ ತಸ್ಯ ಏಕ ಪದಾರ್ಥಸ್ಯ ಸಚ್ಚಿದಾನಂದಸ್ಯ ವಿಚಾರಣೇನ ಜ್ಞಾನಪೂರ್ವಕಂ ಲಾಭಪರ್ಯಂತಂ ಯಹ ಕ್ರಮಃ ಸಹ ಏವ ಕ್ರಮಃ ನಾಮ ವೇದವಿದ್ಯಾ ವೇದವಿದ್ಯಾಯಾಃ ಮುಖ್ಯಃ ವಿಷಯಃ ಕಃ ಇತ್ಯುಕ್ತौ एषः एव यदि वेदः न बोधयति तर्हि सच्चिदानन्दं ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म प्रज्ञानं ब्रह्म अयमात्मा ब्रह्म अहं ब्रह्मास्मि एवं बोधः मनुष्यस्य स्वबुद्ध्या न शक्यः अन्येन प्रमाणेन अवगन्तुं न शक्यं केवलं वेदः एकः एव अत्र प्रमाणं वेदः एव अत्र प्रमाणम् इति मत्वा एव बादरायणः ब्रह्मसूत्रकारः वदति शास्त्रयोनित्वात् तत्र शास्त्रयोनित्वात् इत्यत्र भगवत्पूज्यपादाः शङ्कराचार्याः एवं कथयन्ति शास्त्रं ऋग्वेदादिः शास्त्रं नाम वेदः एव शासनं कर्तुं यस्य सामर्थ्यमस्ति तत् खलु शास्त्रम् सर्वस्यापि शासनं कर्तुं सामर्थ्यं वेदभिन्नस्य कस्य अस्ति अन्यस्य कस्यापि नास्ति अतः शास्त्रम् इत्युक्तौ वेदः एव वेदार्थबोधनाय वेदार्थप्रकाशनाय ये अन्ये विचाराः सन्ति ऋषिकृताः मुनिकृताः तान् सर्वान् विचारान् अपि वयं शास्त्रमिति स्वीकुर्मः किञ्च शास्त्रपदार्थस्य मुख्यः अर्थः वेदः एव तस्मादेव वेदात् शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् पुराणेषु बहुधा तादृशी प्रसिद्धिः अस्ति एषः एव भावः गीतायां 15 अध्याये अर्जुनं प्रति बोधयति भगवान् श्रीकृष्णः सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनञ्च अयं पूर्वार्धः उत्तरार्धे वदति वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहं सर्वैः वेदैः वेद्यः पदार्थः कः अहमेव यः एकः पदार्थः नित्यः अस्ति सर्वगतः अस्ति अचलः अस्ति सच्चिदानन्दः अस्ति नित्यशुद्धबुद्धमुक्तस्वभावः अस्ति कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः अस्ति सर्वतन्त्रस्वतन्त्रः अस्ति तादृशः यः एकः पदार्थः सः एव वेदैश्च सर्वैरहमेव वेद्यः अहमिति पदेन भगवान् अत्र आदिशति सः पदार्थः अहं वेदेन एव बोध्यः गम्यः वेद्यः पुनः अग्रे वदति वेदान्तकृत् वेदविदेव च वेदान्तकृत् कः अहमेव वेदवित् कः अहमेव वेदान्तकृत् अहमेव
एतद्द्वयमपि सः एव पदार्थः परमात्मा एव इति कारणेन तत्र शास्त्रयोनित्वात् इत्यत्र द्विविधः समासः प्रवर्तते। शास्त्रं योनिः यस्य सः शास्त्रयोनिः अथवा शास्त्रस्य योनिः शास्त्रयोनिः वेदान्तं करोति इति वेदान्तकृत्। नाम आरम्भतः अन्तपर्यन्तं सर्वस्यापि वेदस्य यः कर्ता। किञ्च तत्रापि कर्तृत्वं यथा अस्मदादिकं कर्तृत्वं भवति तादृशं न। तदेव सायणाचार्याः भाष्यस्य आरम्भे वदन्ति यस्य निश्वसितं वेदाः अप्रयत्नेन सहजतया निश्वासरूपेण एव सर्वे वेदाः उद्भूताः प्रादुर्भूताः उत्पन्नाः इति न प्रादुर्भूताः। यतो हि ज्ञानं नित्यं शब्दः नित्यः शब्दः अपि नित्यः ज्ञानमपि नित्यं। ज्ञानमिति अनित्यः पदार्थो न नित्यः पदार्थः अस्मात्। अस्तु एवं प्रकारेण यः वेदः अस्ति तस्य विचारः कर्तव्यः अथवा लाभपदेन उपनयनानन्तरं गुरुसमीपं गत्वा यत् अक्षरस्वीकारः अक्षररूपेण वेदमन्त्राणां स्वीकारः अध्ययनं भवति सः लाभः। यत् लब्धं तस्य विचारः। विचाराभावे वेदाध्ययनमपि पूर्णं न भवति। पुनः भारतीयानां जीवनविषये यदि पश्यामः धर्मशास्त्राणि वदन्ति वेदाभ्यासो हि विप्राणां तपः परमिहोच्यते। विप्राणां परमं तपः किम् इत्युक्तौ वेदानाम् अभ्यासः एव। रामायणस्य आरम्भे महर्षिः वाल्मीकिः अपि तदेव वदति तपस्वाध्यायनिरतम्। अत्र स्वाध्यायः नाम वेदाभ्यासः। तादृशस्य वेदस्य विचारावसरः इदानीम् अस्माभिः अत्र लब्धः इति अहोभाग्यं। वेदार्थविचारे वयम् अस्मिन् पर्याये अद्यारभ्य यतो हि ऋग्वेदस्य समग्रस्य पारायणं भवति अतः ऋग्वेदस्य एव विचारः भवतु इति तात्पर्यम्। तत्र वेदः काण्डद्वयोपपाद्यः। काण्डद्वयोपपाद्याय कर्मब्रह्मस्वरूपिणे स्वर्गापवर्गदात्रे च यज्ञेशाय नमो नमः एवं होमान्ते प्रार्थयते यजमानः। काण्डद्वयं नाम किं? कर्मकाण्डं ज्ञानकाण्डञ्च। कर्मकाण्डस्य तात्पर्यं यथा शंकराचार्याः वदन्ति चित्तस्य शुद्धये कर्म। चित्तशुद्ध्यर्थं कर्मानुष्ठानं तदनन्तरं वस्तूपलब्धये ज्ञानकाण्डं। चित्तशुद्ध्यर्थं यत् कर्मकाण्डं तस्य विचारः अस्मिन् प्रसंगे वयं साक्षात् न पश्यामः। सः स्वतन्त्रः विषयः। तस्य इदानीम् अवकाशः नास्ति, तस्य अवसरः अपि नास्ति, अर्हता अपि नास्ति। किञ्च ज्ञानं सर्वेषाम् आवश्यकम्। ज्ञानं केवलं सन्यासिनां गृहस्थानाम् अनावश्यकम् इति केचन वदन्ति। किञ्च अस्मिन् विषये अपि भगवत्पूज्यपादाः आचार्याः वदन्ति यावज्जीवं त्रयस्सेव्याः
ವೇದಾಂತಃ ಗುರು ಈಶ್ವರ ಯಾವಜ್ಜೀವತಿ ಪ್ರತಿನಿತ್ಯಂ ಜ್ಞಾನಾರ್ಜನಂ ಕರ್ತವ್ಯ. ಜ್ಞಾನಂ ನಾಮ ಗೀತಾಯಾः 13 अध्याये स्पष्टं वदति एतद् भिन्नम् अज्ञानमिति. प्रायः इदानीं यः लोकव्यवहारः लोकजीवनं तत्सर्वम् अज्ञानाधारितम् अस्ति. ज्ञानचिन्तनम् अत्यन्तं न्यूनं भवति. यादृशं ज्ञानचिन्तनं भारतानां वैदिकानाम् अस्मत्पूर्वजानां वैदिकवाङ्मये वेदसाहित्ये दृश्यते तादृशम् अन्यत्र कुत्रापि नास्ति. अतः ज्ञानचिन्तनाय नाम ज्ञानकाण्डस्य अभ्यासाय इदानीं वयं प्रस्तुताः. तदपि ऋग्वेदस्य आधारेण. इदानीं किञ्चित् ऋग्वेदस्य स्वरूपं परिशीलयामः. महर्षिः वेदव्यासः एकं वेदं चतुर्धा व्यभजत् इति प्रसिद्धम्. पैलाय ऋग्वेदं, वैशम्पायनाय यजुर्वेदं, जैमिनये सामवेदं, सुमन्तवे अथर्ववेदं च अपाठयत्. ते पैलादयः स्वं स्वं गुरोः सकाशात् प्राप्तं वेदं शिष्यप्रशिष्य परम्परया शाखोपशाखाभिः पोषितवन्तः, रक्षितवन्तः. तत्र ऋग्वेदस्य 21 संख्याकाः शाखाः, यजुर्वेदस्य 100 शाखाः. 100 इत्यत्र एकाधिकं शतम् अथवा शतम् इत्यपि तत्र मतद्वयमस्ति. सामवेदस्य 100 शाखाः, अथर्ववेदस्य 9 शाखाः पूर्वम् आसन् इति व्याकरणमहाभाष्ये भगवान् पतञ्जलिः वदति. अन्येपि पूर्वाचार्याः वदन्ति. तत्र पैलशिष्येषु माण्डूकेयः, शाकलः, शैशिरः एवं केचन मुख्याः शिष्याः. तेषु अन्यतमः शाकलः. तस्य शाकलस्य नाम्ना एव इदानीं शाकलशाखा इति प्रसिद्धः. इदानीं सर्वत्र प्रसिद्धः यः ऋग्वेदः सः शाकलशाखया प्रसिद्धः. अस्यां शाकलशाखायां यदि स्वरूपतः पश्यामः तर्हि दशमण्डलात्मिका संहिता नाम यत्र मंत्राः सन्ति, 40 अध्यायात्मकं ब्राह्मणं, प्रायः 20 अध्यायात्मकम् आरण्यकम् उपनिषच्च एवम् अस्य सामान्यतः ग्रन्थविस्तारः. पुनः अस्य षडङ्गानि भवन्ति वेदस्य. तदपि प्रसिद्धमस्ति. यथा पाणिनिः शिक्षायां वदति, छन्दः पादौ तु वेदस्य, पिङ्गलस्य छन्दः वेदस्य पादस्थानीयः, हस्तौ कल्पोऽथ पठ्यते. कल्पशास्त्रं नाम येन वैदिकानि कर्माणि अनुष्ठीयन्ते तत्र सर्वं यज्ञस्वरूपं सर्वं वेदस्वरूपं सम्यक् अवगत्य
प्रयोगसौकर्यार्थं यथाक्रमं ऋषयः सूत्राणि रचितवन्तः। तानि सूत्राणि येषु ग्रन्थेषु ते ग्रन्थाः श्रौतसूत्रग्रन्थाः इति प्रसिद्धाः। ते श्रौतसूत्रग्रन्थाः एव कल्पशास्त्रम् इति कथ्यते। तद् वेदस्य हस्तस्थाने भवति कल्पशास्त्रं। तत्र कल्पसूत्राणि यज्ञाधारेण भवन्ति। यज्ञः त्रिभिर्वेदैः जायते। यज्ञे एकं कार्यं भवति हौत्रमिति, एकं कार्यं भवति औद्गात्रमिति, एकं कार्यं भवति आध्वर्यवमिति। यः ऋग्वेदमन्त्रैः यज्ञं सम्पादयति सः होता इति प्रसिद्धः। तस्य कार्यं हौत्रमिति। तत्सम्बद्धः वेदः ऋग्वेदः। सः शस्त्राणि पठति, याज्ञापुरोणवाक्याश्च पठति। देवतानाम् आवाहनं करोति। एवं हौत्रकर्माणि भवन्ति। तथैव उद्गाता इति कश्चन भवति। सः सामवेदी भवति। सः सामगायनेन तस्य स्तोत्रम् इति वैदिकी संज्ञा भवति। स्तोत्रैः यज्ञं सम्पादयति। सः एकः गणः, होता एकः गणः। होतृगणे होत्रा सह अन्ये त्रयः, औद्गात्रगणे उद्गात्रा सह अन्ये त्रयः। यज्ञस्य किं वदामः, परिशीलनार्थं, दोषराहित्यार्थं, अपवादनिराकरणार्थं, यज्ञसन्धानार्थं यद् महत्वपूर्णं कार्यं भवति तत् कार्यं यः करोति सः ब्रह्मा इति कथ्यते। तस्यापि गणः, तस्मिन् गणे अपि त्रयः भवन्ति। ब्रह्मणः सह एवं चत्वारः भवन्ति। किञ्च मुख्यः यज्ञः यजुर्वेदेन भवति। अवशिष्टं सर्वं यज्ञः अध्वर्युः सम्पादयति। तस्मादेव यज्ञस्य प्रधानम् अध्वर्युम् इति वदामः। सः यजुर्वेदज्ञः भवति। एवं वेदानां यः विभागः अस्ति तत्र हौत्रकर्माणि ऋग्वेदसम्बन्धीनि। तत्र हौत्रे कर्मणि याः ऋचः पठ्यन्ते तासां संग्रहः एकत्र अस्ति। तं संग्रहं ऋग्वेदसंहिता अथवा ऋक्संहिता इति नाम्ना वदामः। यस्मिन् 10 मण्डलानि, 81 अनुवाकाः, 64 अध्यायाः, 8 अष्टकाः, 64 अध्यायाः, एवं तस्य स्वरूपं भवति। एताभिः ऋग्भिः का देवता कस्मिन् प्रसंगे कथं स्तोतव्या, कथं होतव्या, कस्याः देवतायाः हविः प्रदानसमये का ऋक् पठनीया, एतत् सर्वं यद् बोधयति तन्नाम ब्राह्मणम्।
संहितायां ब्राह्मणे कर्मसम्बद्धः यः विषयः सः सर्वोऽपि विषयः प्रयोगसौकर्यार्थं सूत्रशः क्रमेण एकत्र दृश्यते तदेव कल्पः इति वेदस्य अङ्गं। तत्र ऋग्वेदस्य कल्पसूत्रं भगवान् आश्वलायनः अरचयत्। तत्र 16 अध्यायाः सन्ति। तत्र 4 अध्यायेषु गृह्याणि कर्माणि सन्ति, 12 अध्यायेषु श्रौतानि कर्माणि सन्ति। तदनन्तरं ज्योतिषाम् अयनं चक्षुः, लगधस्य ज्योतिषं वेदस्य चक्षुः इति अङ्गं, येन कालज्ञानं भवति। कालज्ञानमन्तरा यज्ञस्य अनुष्ठानं न शक्यते। तदनन्तरं निरुक्तं श्रोत्रमुच्यते। वेदाङ्गेषु निरुक्तमिति यदङ्गं तन्नाम वेदस्य श्रोत्रस्थानीयं कर्णस्थानीयं। निरुक्तमिति महर्षेः यास्कस्य 14 अध्यायात्मकं शास्त्रम्। समाम्नाय समाम्नातः स व्याख्यातव्यः। समाम्नायः इत्युक्तौ मन्त्रब्राह्मणयोर्वेदनामधेयम् इति वेदपदवाच्यः यः ग्रन्थभागः सः सर्वोऽपि समाम्नायपदवाच्यः। तस्य व्याख्या कर्तव्या। तदर्थमेव निरुक्तं शास्त्रं प्रवृत्तम्। तस्मात् बहवः एवं वदन्ति, अत्र अमेरिकादेशे बहुभ्यः वर्षेभ्यः पूर्वं महर्षि महेश योगी इति कश्चन भारतीयः आगतः योगशास्त्रस्य प्रचारार्थं। भावातीतं ध्यानं सः अपाठयत्। तस्य लक्षशः शिष्याः अत्र सन्ति। तस्य विश्वविद्यालयाः अपि इदानीमपि अत्र सन्ति। सः वदति स्म, अपौरुषेयस्य वेदस्य भाष्यमपि अपौरुषेयमेव। तन्नाम ब्राह्मणं। ब्राह्मणम् इति यदस्ति साहित्यं तद्वस्तुतः वेदभाष्यमेव। कालान्तरेण केवलं भाष्यपठनेन ब्राह्मणपठनेन वेदार्थस्य अवगमनं जनानां दुश्शकं जातम्। अतः महर्षिः यास्कः निरुक्तं शास्त्रं रचितवान्, येन शब्दानां सम्यक् अवगमः भवेत्। तदर्थमेव पाणिनेः व्याकरणं शास्त्रमपि प्रवृत्तं। तस्मात् व्याकरणशास्त्रस्य प्रयोजनकथनावसरे महाभाष्यकारः पतञ्जलिः वदति, रक्षार्थं वेदानाम् अध्येयं व्याकरणं। व्याकरणं किमर्थम् अध्येयं? वेदानां रक्षणार्थम्। अस्तु, तन्निरुक्तशास्त्रं वेदस्य श्रोत्रस्थानीयं भवति। ततः परं निरुक्तं श्रोत्रम् उच्यते। शिक्षाशास्त्रं वेदस्य नासास्थानीयं भवति, घ्राणस्थानीयं भवति। अन्ते व्याकरणशास्त्रं वेदस्य मुखस्थानं भवति। एवं षडङ्गसहितः वेदः अस्मान् कल्पतरुरिव, कामधेनुरिव, चिन्तामणिरिव सर्वं प्रयच्छति। यद्यत् कामयते तत्सर्वं प्रयच्छति। तस्य काण्डद्वयं यदस्ति, कर्मकाण्डं ज्ञानकाण्डं, तत्र कर्मकाण्डसम्बद्धः विषयः
संहितायां ब्राह्मणे समाप्तः तदनन्तरं ज्ञानकाण्डस्य आरम्भः कर्तव्यः प्रवृत्तिमार्गः निवृत्तिमार्गः पूर्वमार्गः उत्तरमार्गः ज्ञानकाण्डस्य विचारावसरे न केवलं ऋग्वेदे न केवलम् ऐतरेय ब्राह्मणे अपितु छान्दोग्ये बृहदारण्यकोपनिषदि नाम शतपथ ब्राह्मणे सर्वत्रापि तैत्तिरीये अपि आदौ उपासनाः कथिताः सन्ति। कर्मणः ज्ञानस्य च मध्ये कर्मज्ञानयोर्मध्ये उपासनाः कथिताः। वेदान्तशास्त्रे अपि बह्व्यः उपासनाः सन्ति। ताः उपासनाः विद्यानाम्ना प्रसिद्धाः। मधुविद्या इति, दहरविद्या इति, एवं प्राणविद्या इति, उद्गीतविद्या इति अनेकाः विद्याः तत्र तत्र उपनिषत्सु वयं पश्यामः। तथा अत्र ऋग्वेद समाम्नाये अपि कर्मकाण्डस्य समाप्तेः अनन्तरं ज्ञानकाण्डस्य आरम्भात् पूर्वं मध्ये उपासना प्रतिपादिता। यद्यपि मुख्यतया एका एव उपासना अत्र प्रतिपादिता अस्ति, तथापि उपासना स्वरूपम् अत्यन्तं विस्तृतम्, अत्यन्तं गभीरम्, अत्यन्तं विशिष्टम् अस्ति इति कारणेन तत्र त्रयः अध्यायाः केवलम् उपासनायाः विचारार्थमेव सन्ति। इदानीं वयम् ऐतरेय आरण्यकस्य स्वरूपं पश्यामः। अरण्ये पठ्यमानम् इति आरण्यकम् इति सामान्या एव प्रसिद्धिः। इदानीं कथञ्चित् अस्माकं संस्कृतपदम् अरण्ये इव अस्ति, नाम यत्र गृहस्थाः न वसन्ति, यत्र गृहस्थाः न वसन्ति तदारण्यम् इति कारणेन वयमिदानीम् अत्र आगताः गृहं त्यक्त्वा इति कारणेन अरण्यवासः इव अत्र आरण्यकस्य विचारः। अरण्ये एव उपनिषदामपि चिन्तनं विचारः भवति। अत्र आरण्यके पञ्च आरण्यकानि सन्ति। ऋग्वेदारण्यकेषु पञ्च आरण्यकानि सन्ति। तत्र प्रथमारण्यकं पञ्चमारण्यकम् एवं आरण्यकद्वयं यद्यपि अरण्ये पठनीयं ज्ञानकाण्डसम्बद्धम् अथवा उपासनाकाण्डसम्बद्धं भवेत् इति अस्ति, तथापि अत्र तु प्रथम पंचम आरण्यकयोः पुनः एकवारं कर्मचिन्तनमेव अस्ति। कर्मसु यत् अन्तिमं कर्म नाम ऋग्वेद आधारेण यानि कर्माणि भवन्ति तेषु कर्मसु यत् अन्तिमं कर्म तस्य नाम अस्ति महाव्रतम् इति। महाव्रतम् इति एकस्य कर्मणः नाम। तत्तु महाव्रतस् तत्र महाव्रतम् इति यः संस्कारः संस्काररूपेण महाव्रतस्य अध्ययनार्थं सः संस्कारः तन्न महाव्रतम् इति एकः यज्ञः। गवामयन नामके संवत्सरात्मके सत्रे अन्तिमदिनात् प्राग्दिने नाम उपान्त्यदिने अनुष्ठेयः यज्ञः महाव्रतसंज्ञकः। तस्य महाव्रतयज्ञस्य अध्ययनार्थं महाव्रतसंस्कारः उपनयनानन्तरं तेन संस्कारेण संस्कृतो भूत्वा अध्ययनं कुर्यात्। सोऽपि विषयः बहवः न जानन्ति। उपनयनानन्तरं समावर्तनात् पूर्वं मध्ये
चत्वारः संस्काराः भवन्ति। तान् संस्कारान् बहवः न जानन्ति। केवलं षोडशसंस्काराः इति वदन्ति, किञ्च षोडशसंस्काराणां नामानि वदन्तु इत्युक्तौ न जानन्ति। के ते? उपनयनं दशमः संस्कारः, विवाहः षोडशसंस्कारः, अन्तिमः संस्कारः। केचन प्रेतसंस्कारः अन्तिमसंस्कारः इति वदन्ति। प्रेतसंस्कारः अहं न करोमि खलु, मम प्रेतसंस्कारः पुत्रः करोति, तर्हि तत् पुत्रस्य कर्म, मम कर्म नास्ति। तद् मम कर्म नास्ति, पुत्रस्य कर्म। तस्मात् तस्य गणनं मम संस्कारेषु कथं भवति? मम संस्कारेषु न भवति। मम संस्कारेषु षोडशः संस्कारः विवाहः एव, 15 संस्कारः समावर्तनम्। उपनयनानन्तरं समावर्तनपर्यन्तं मध्ये 4 संस्काराः भवन्ति। वेदव्रतचतुष्टयम् इति तेषां सामान्यं नाम। यतोहि एते संस्काराः शाखाभेदेन वेदभेदेन भिन्नाः भवन्ति। किञ्च एतेषां संस्काराणां तात्पर्यम् अध्ययन अधिकारसिद्धिः। यथा वेदाध्ययनसिद्धिः उपनयनसंस्कारेण भवति, तथा उपनिषदाम् अध्ययनसिद्धिः एतैः संस्कारैः भवति। तत्र यतोहि एकस्य आरण्यकस्य नाम महाव्रतारण्यकमस्ति, एकस्य आरण्यकस्य नाम उपनिषत् आरण्यकमिति अस्ति, एकस्य आरण्यकस्य नाम महानाम्नी इति अस्ति। इति कारणेन 3 संस्काराः, महाव्रतम् इति एकः संस्कारः, महानाम्नी इति एकः संस्कारः, ततश्च उपनिषत् संस्कारः। नाम एतैः वेदाध्ययनं पूर्णं भवति। एतैः संस्कारैः संस्कृतः सन् एतेषाम् अध्ययनोत्तरं यदा वेदाध्ययनं सम्पूर्णं भवति तदा अधीतविद्यः शिष्यः गुरवे दक्षिणां ददाति। सा दक्षिणा गोमिथुनरूपा। तद्दक्षिणादानमपि संस्कारपूर्वकं भवति इति तस्य संस्कारस्य नाम गोदानसंस्कारः। गोदानसंस्कारव्रतं, महानाम्नी व्रतं, महाव्रतम्, उपनिषद्व्रतं, गोदानव्रतम्, एवं 4 संस्काराः। अस्तु, भवतः प्रश्नस्य समाधानार्थं विषयान्तरं किञ्चित् एवमस्ति। अस्तु, तर्हि एवम् आरण्यकस्य स्वरूपं तत्र प्रथमारण्यकं, पञ्चमारण्यकम्, आरण्यकद्वयं, पुनः महाव्रतम् इति यः यज्ञः कर्मसु यत् अन्तिमं कर्म तस्य प्रतिपादकं भवति। तृतीयारण्यकम् उपनिषत् आरण्यकमिति प्रसिद्धम्। अथा तत्संहिताया उपनिषत्, संहितोपनिषत् इति तस्य नाम। अतः तत्र संहितातत्त्वस्य विचारः भवति, अन्ये विषयाः भवन्ति। चतुर्थमारण्यकं महानाम्नी संज्ञकमस्ति, तत्र महानाम्नी विचारः अस्ति। अस्माकम् इदानीम् अस्मिन् पर्याये अद्यारभ्य 10 दिनपर्यन्तं यः अभ्यासः वेदविचारः तस्य विषयः अस्ति द्वितीयारण्यकम्। अत्र द्वितीयारण्यके 7 अध्यायाः सन्ति। तत्र 7मः अध्यायः शान्ति अध्यायः, शान्तिमन्त्रः एकः एव मन्त्रः, एकः अध्यायः। ऋग्वेदस्य यत् महावाक्यम् अस्ति तत् 6ठे अध्याये अन्ते आगच्छति। प्रज्ञानं ब्रह्म इति 4 वेदमहावाक्येषु यत् प्रथमं वेदमहावाक्यं प्रज्ञानं ब्रह्म इति, तत् ऐतरेय द्वितीयारण्यकस्य 6ठे अध्याये अन्ते आगच्छति। इदानीं वयं द्वितीयारण्यकम्
अद्यारभ्य पश्यामः। तत्र सप्तानाम् अध्यायानां विचारार्थम् एषः कालावधिः अस्माभिः स्वीकृतः अस्ति। इदानीं सन्ध्यासमयः, सन्ध्यावन्दनोत्तरम् आरम्भं कुर्मः। यदि अद्यैव किञ्चित् पठामः तर्हि सन्ध्यावन्दनोत्तरं 10 निमेषात्मकं विरामं स्वीकृत्य अथवा श्वः पठामः। अद्य अत्रैव स्थगयामः यथा भवन्तः सर्वे चिन्तयन्ति। इदानीं सन्ध्याविरामः।